त्रयोदशोऽध्यायः सुरथवैश्ययोर्वरप्रदानम् ध्यानम् ॐ बालार्कमण्डलाभासाञ्चतुर्बाहुन् त्रिलोचनाम् पाशाङ्कुशवरा भीतिर्धारयन्तीम् शिवाम् भजे ऋषिरुवाच एतत्ते कथितं भूप देवीमाहात्म्यमुत्तमम् एवम् प्रभावा सा देवी ययेदम् धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैः महाराज शरणम् परमेश्वरीम् आराधिता सैवनृणाम् भोगः स्वर्गापवर्गदा मार्कण्डेय उवाच इति तस्य वच श्रुत्वा सुरथः स नराधिपः प्रणिपत्यमहाभागम् तम् ऋषिम् संशितव्रतम् राज्यापहरणेन च जगामसद्यस्तपसे स च वैष्यो महामुने सन्दर्शनार्थमम्बाय नदीपुलिनसंस्थितः स च वैश्यस्तपस्तेपे देवी सूक्तम् परञ्जपन् तौ तस्मिन्पुलिने देव्याः कृत्वा मूर्त्तिम् महीमयी अर्हणाञ्चक्रुतुस्तस्याः पुष्पधूपाग्नितर्पणैः निराहारौ यताहारौ तन्मनस्कौ समाहितौ ददतु स्तौ बलिञ्चैव निजगात्राश्रुगुक्षितम् एवं समाराधयतोस्त्रिभिर्वर्षैर्यतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षम् प्राहचण्डिका